श्रीनिवास स्वामी परिपूर्णकृपाकटाक्षसिद्ध्यर्थं दिव्यश्रीचरणारविन्दयोः तुलसीदलार्चनां करिष्ये। ॐ श्रीमते नमः। ॐ वासुदेवाय नमः। ॐ सङ्कर्षणाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ मत्स्याय नमः। ॐ कूर्माय नमः। ॐ वराहाय नमः। ॐ नारसिंहाय नमः। ॐ वामनाय नमः। ॐ भार्गवरामाय नमः। ॐ दशरथरामाय नमः। ॐ बलरामाय नमः। ॐ श्रीकृष्णाय नमः। ॐ कल्किने नमः। ॐ आनन्दनिलय विमानस्थाय नमः। श्री सिन्धुपुरी निवासाय नमः। श्रीभूमनीलालमेलुमङ्गानायिका समेत श्री श्रीनिवास स्वामी परब्रह्मणे नमः। भक्ताभीष्टफलप्रद स्वामिने नमः। सर्वराज उपचार पूजा समर्पयामि।